प्रातः स्मरामि परमेश्वरवक्त्रपद्मं फालाक्षिकीलपरिशोषितपञ्चबाणम् भस्मत्रिपुण्ड्ररचितं फणिकुण्डलाढ्यं कुन्देन्दुचन्दनसुधारसमन्दहासम् प्रातर्भजामि परमेश्वरबाहुदण्डान् खट्वाङ्गशूलहरिणाः पिनाकयुक्तान् गौरीकपोलकुचरञ्जितपत्ररेखान् सौवर्णकङ्कणमणिद्युतिभासमानाम् प्रातर्नमामि परमेश्वरपादपद्मम् पद्मोद्भवामरमुनीन्द्रमनोनिवासम् पद्माक्षनेत्रसरसीरुहपूजनीयम् पद्माङ्कुशध्वजसरोरुहलाञ्छनाढ्यम् प्रातः स्मरामि परमेश्वरपुण्यमूर्तिम् कर्पूरकुन्दधवलं गजचर्मचेलं गङ्गाधरं घनकपर्दिविभासमानं कात्यायनीतनुविभूषितवामभागम् प्रातः स्मरामि परमेश्वरपुण्यनाम श्रेयःप्रदं सकलदुःखविनाशहेतुं संसारतापशमनं कलिकल्मषघ्नं गोकोटिदानफलदं स्मरणेन पुंसाम् श्रीपञ्चरत्नानि महेश्वरस्य भक्त्या पठेद्यः प्रयतः प्रभाते आयुष्यमारोग्यमनेकभोगान् प्राप्नोति कैवल्यपदं दुरापम् इति श्रीमच्छङ्कराचार्यकृतं महेश्वरपञ्चरत्नस्तोत्रं सम्पूर्णम्।